नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः अर्जुनविषादयोगमिति प्रथम अध्यायात् समुद्धृतः 24 श्लोकः अहम् अत्र पठामि। संगरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। अथ श्लोकस्य पदच्छेदः। संगरः नरकाय एव कुलघ्नानां कुलस्य च पतन्ति पितरः हि येषां लुप्तपिण्डोदकक्रियाः। अथ श्लोकस्य अन्वयः। संगरस्य कुलस्य कुलघ्नानां च नरकाय एव हि येषां पितरः लुप्तपिण्डोदकक्रियाः पतन्ति। अथ श्लोकस्य अस्य सारांशः। जातिसंकरः वर्णमिश्रणं च कुलस्य कुलनाशकानां च नरकहेतवे सम्भवति। यतः कुलनाशकानां पितरः पिण्डोदकक्रियां विना नरके एव अधः पतन्ति। धन्यवादः।